देवी रोहिणी रुचिरानला श्रीमान् मृगशिरा भद्रा आद्रा च परमोज्ज्वल पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबल नक्षत्रमातरोह्येताः प्रभामाला विभूषिताः महादेवार्चने सक्ता महादेवानुभावितः पूर्वाभागे स्थिता घेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु पाल्गुनी उत्तरा श्रेष्ठा हस्ता चित्रा तदोत्तमा स्वाती विशाखामरदा दक्षिणस्थानसंस्थिताः अर्चयन्ति सदा देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यम् पूर्वं शिवचोदिताः अनुराधा कदा ज्येष्ठा मूलमृद्धिबलान्वितं मूला बुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा अभिजिन्नामनक्षत्रम् श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रापदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिता शिवार्चनपरा नित्यं शिवाजानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः कृत्तिका परमादेवी रोहिणीरुचिरानला श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वला पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबला नक्षत्रमातरुह्येताः प्रभामाला विभूषिताः महादेवार्चने सक्ता महादेवानुभावितः పూర్వాగే స్థిత శాతి కు మే సదా పూర్వా చైవతు పాల్గుని ఉత్తరా ఫాల్గొని శ్రేష్ట హస్త చిత్రమా वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ति सदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यम् कुर्वन्तु शिवचोदिताः अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितं मूला बुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा अभिजिन्नामनक्षत्रं श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रा पदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महामीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाचानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः कृत्तिका रोहिणी रोहिणीरुचिरान श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वल पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबला नक्षत्रमातरो ह्येताः प्रभामाला विभूषिताः महादेवानुभावितः పూర్వాగే స్థిత శాతి కు స మగా సర్వుణోపేత పాల్గుని ఉత్తరా ఫాల్గొని శ్రేష్ట స్వాతి విశాఖ మరదా దక్షిణస్థన సంస్థితా अर्चयन्ति सदा देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितम् मूला बुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा अभिजिन्नामनक्षत्रं श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रापदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महामीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाजानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः कृत्तिका परमादेवी रोहिणी रुचिरानना श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वला पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबला नक्षत्रमातरोह्येताः प्रभामाला विभूषिताः महादेवार्चने सक्ता, महादेवानुभावितः पूर्वाभागे स्थिता खेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी फाल्गुनीश्रेष्ठा हस्ता चित्रा तदोत्तमा स्वाती वरदा दक्षिणस्थानसंस्थिताः <laughs> अर्चयन्ति सदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितं मूलाबुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा भिजिन्नामनक्षत्रं श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रा पदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाज्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः कृत्तिका परमादेवी रोहिणीरुचिरान श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वला पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबला नक्षत्रमातरोहेताः प्रभामाला विभूषिताः महादेवानुभावितः స్థితా పూర్వాగే స్థిత శాతి కు సర్వుణోపేత పూర్వాల్గూనీ ఉత్తరా ఫాల్గని శ్రేష్ట హస్త చిత్రమాతి విశాఖ వరదా दक्षिणस्थानसंस्थिताः अर्चयन्ति सदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिताः अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितं मूला बुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा अभिजिन्नामनक्षत्रं श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वाभाद्रापदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाजानैकमानसाः शान्तिं कुर्वन्तु मे नित्यम् सर्वकालं सुबोदयाः कृत्तिका परमादेवी रोहिणीरुचिरानला श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वला पुनर्वस्तुस्तधा पुष्या आश्लेषाधमहाबला नक्षत्रमातरोह्येताः ह्येताः प्रभामाला विभूषिताः महादेवार्जनेसक्ता महादेवानुभावितः पूर्वाभागे स्थिता खेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु फाल्गुनी उत्तरा पाल्गुनी श्रेष्ठा हस्ता चित्रा तदोत्तमा स्वाती विशाखा वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ति सदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येत तेजसा परिभूषिता ममापि शान्तिकं नित्यं कुर्वन्तु शिवचोदिता अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितं मूलाबुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढाचोत्तरशुभा अभिजिन्नामनक्षत्रं श्रवणं परमोज्ज्वलः एताः पश्चिमतो दीप्ता राजनुते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतभिषा च पूर्वा भाद्रा पदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाजानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः कृत्तिका देवी रोहिणीरुचिरान श्रीमान् मृगशिराभद्रा आद्रा च परमोज्ज्वला पुनर्वस्तुस्तथा पुष्या आश्लेषाधमहाबला नक्षत्रमातरोह्येताः प्रभामाला विभूषिताः महादेवार्जनिषक्ता महादेवानुभावितः पूर्वाभागे स्थिता खेताः शान्तिं कुर्वन्तु मे सदा मघा सर्वगुणोपेता पूर्वा चैव तु पाल्गुनी उत्तरा फाल्गुनी श्रेष्ठा हस्ता चित्रा तदोत्तमा स्वाती वरदा दक्षिणस्थानसंस्थिताः अर्चयन्ति सदा कालं देवं त्रिभुवनेश्वरं नक्षत्रमारोह्येता तेजसा परिभूषिता ममापि शान्तिकं नित्यम् कुर्वन्तु शिवचोदिताः अनुराधा तदा ज्येष्ठा मूलमृद्धिबलान्वितं मूला बुद्धिबलान्वितता पूर्वाषाढा महावीर्या आषाढा चोत्तरशुभा अभिजिन्नामनक्षत्रम् श्रवणं परमोज्वलः एताः पश्चिमतो दीप्ता राजन्ते राजमूर्तयः ईशानं पूजयन्त्येताः सर्वकालं शुभान्विताः मम शान्तिं प्रकुर्वन्तु विभूतिभिः समन्विताः धनिष्ठा शतविषा च पूर्वा भाद्रा पदा तदा उत्तरा भाद्ररेवत्या अश्विनी च महद्धिका भरणी च महावीर्या नित्यमुत्तरतः स्थिताः शिवार्चनपरा नित्यं शिवाज्यानैकमानसाः शान्तिं कुर्वन्तु मे नित्यं सर्वकालं सुबोदयाः इति नक्षत्रशान्तिस्तोत्रं सम्पूर्णम्